नैयायिक प्रवरेण गदाधर भट्टाचार्येण विरचिते व्युत्पत्तिवादाख्ये ग्रंथे कश्चन विषयः निरूप्यते। तत्र व्युत्पत्तिवादः इति ग्रंथस्य नाम, व्युत्पत्तिर्नाम शाब्दबोध आकांक्षाज्ञानयोः विशेष कार्यकारण भाव विज्ञानं व्युत्पत्तिः। एतादृश शब्दबोधं प्रति इदम् आकांक्षाज्ञानं कारणम् इत्येवम् आकांक्षाज्ञान विशेषस्य शब्दबोधस्य च यः कार्यकारण भावो वर्तते तादृश कार्यकारण भाव विज्ञानं व्युत्पत्तिः इत्युच्यते। तादृश व्युत्पत्तेः अनुकूलः अयम् ग्रन्थः व्युत्पत्तिवादः। अत्र वादशब्दः वर्तते, तत्र वादः जल्पः वितण्डा इति कथात्रयम् श्रूयते शास्त्रे। मतांतर खंडन परमे मतांतर खंडनमेव परमम् उद्देश्यम् इति भवति सा कथा वितंडा कथा भवति। यस्याम कथायाम मतांतर खंडनम स्वमत समर्थनम एतदुभयम् वर्तते सः ग्रंथः अथवा तादृशी कथा जल्प इत्युच्यते। व्युत्पत्तिवाद ग्रंथ अयञ्च ग्रंथः गदाधर भट्टाचार्य विरचितः। तत्र व्युत्पत्ति तत्त्वं ये बुभुत्सन्ते तेषां आनुकूल्यार्थं तेषां उपकारार्थं रचितोऽयं ग्रंथः। मतांतरखण्डनम् अत्रापि दृश्यते, परन्तु तदुद्देशेन प्रवृत्तिर्नास्ति, अतएव वाद इति तत्र नामकरणं कृतम्। व्युत्पत्त्यनुकूलः वादः अयं ग्रन्थः व्युत्पत्तिवादः इत्युच्यते इति। नैयायिकैः शाब्दबोधः वाक्यार्थज्ञानम् इत्यादीनि पदानि पर्यायपदानि इति स्वीक्रियन्ते। वाक्यार्थो नाम अथवा शाब्दार्थो नाम शाब्दः इत्यनेन तत्र पदार्थानां यः परस्परं संसर्गः सः वाक्यार्थत्वेन शाब्दत्वेन स्वीक्रियते एतन्मते। वाक्ये अनेकानि पदानि भवन्ति, एकैकमपि पदं स्वार्थं प्रतिपादयन्ति स्वस्वार्थं प्रतिपादयन्ति तानि पदानि, शक्यार्थं वा लक्ष्यार्थं वा तानि पदानि प्रतिपादयन्ति। एवम् अभिहितानां शक्त्या लक्षणया वा अभिहितानां पदार्थानां यः परस्परं संसर्गः सः वाक्यार्थः इति कथ्यते। एतादृशवाक्यार्थस्य ज्ञानं वाक्यार्थज्ञानम् अथवा शाब्दबोधः इत्युच्यते। एतादृशशाब्दबोधः तत्र द्विविधो दृश्यते, भेदान्वयविषयकः अभेदान्वयविषयकश्चेति। यथा नीलो घटः इति वाक्यमस्ति, तत्र घटपदस्य घटत्वविशिष्टे शक्तिः, नीलपदं नीलरूपविशिष्टे लाक्षणिकम्, एवञ्च नीलपदस्य नीलरूपवान् अर्थः। नीलपदार्थस्य नीलरूपविशिष्टस्य तादात्म्यसम्बन्धेन घटपदार्थे घटत्वविशिष्टे अन्वयः। एवञ्च नीलत्वावच्छिन्न नीलनिष्ठप्रकारता निरूपिता
तादात्म्यनिष्ठ संसर्गता निरूपिता घटत्वावच्छिन्नाया विशेष्यता तादृश विशेष्यताशाली ज्ञानम घटो नीलः इति वाक्यात् जायमानं ज्ञानं शब्दबोधः इत्युच्यते। अत्र नीलपदार्थ घटपदार्थयोः यः संसर्गः भासते तादात्म्य संसर्गः अभेद संसर्गः इत्युच्यते। स च तादात्म्य संसर्गः न कस्यापि पदस्य अर्थः घटपदस्य वा नीलपदस्य वा नार्थः किन्तु आकांक्षा बलाद् भासते। आकांक्षा नाम समभिव्याहारः आकांक्षा नीलपद प्रथमांत नीलपद प्रथमांत घटपदयोः यः समभिव्याहारः समान विभक्त्यन्तयोः पदयोः यः समभिव्याहारः सः समभिव्याहारः अत्र आकांक्षा शब्दार्थः। तादृश आकांक्षा ज्ञाने सति तादात्म्य संसर्गबोधः जायते तयोः पदार्थयोः तादात्म्य संसर्गबोधः जायते। एवञ्च समभिव्याहार रूप आकांक्षा ज्ञानम् अभेद संसर्गक शब्दबोधं प्रति कारणम् इत्येवं कार्यकारणभावः ज्ञायते। एवम् अभेदान्वय विषयकः शब्दबोधः एकः भेदान्वय विषयकश्च शब्दबोधः क्वचित् भवति। यथा राज्ञः पुरुषः इत्यत्र राजपदार्थस्य राजा अर्थः षष्ठी विभक्तेः स्वत्वम् अर्थः विभक्त्यर्थे स्वत्वे प्रकृत्यर्थस्य राज्ञः निरूपितत्वसम्बन्धेन अन्वयः राजनिरूपितं स्वत्वम् इति राज्ञः इत्यन्तस्य अर्थः। राजनिरूपितस्वत्वस्य षष्ट्यन्तार्थस्य आश्रयतासम्बन्धेन पुरुषपदार्थे अन्वयः। एवञ्च राजनिरूपितस्वत्वाश्रयः पुरुषः इत्येवं शाब्दबोधो जायते। अत्र राजस्वत्वयोः यः संसर्गः निरूपितत्वख्यः भासते स च अभेदभिन्नः सम्बन्धः। एवमेव स्वत्वस्य पुरुषे यः आश्रयत्वं संसर्गः भासते स च अभेदभिन्नः। अभेदभिन्नः संसर्गः भेदसंसर्गः इति कथ्यते। भेदान्वयबोधः अभेदान्वयबोधः इत्यत्र अभेदान्वयो नाम अभेदाख्यः संसर्गः भेदान्वयो नाम अभेदभिन्नः संसर्गः। एवं रीत्या तत्र शाब्दबोधं प्रति आकांक्षाज्ञानं समभिव्याहाररूप आकांक्षाज्ञानं कारणम् इत्येवं रीत्या यः कार्यकारणभावः वर्तते एतादृशकार्यकारणभावस्य विज्ञानं व्युत्पत्तिः इति कथ्यते। तादृशव्युत्पत्तेः अनुकूलः अयं ग्रन्थः व्युत्पत्तिवादी इति कथ्यते इत्येवम् आशयः। तत्र अभेदान्वयबोधः न भेदान्वयबोधश्च यः भवति तत्र संसर्गः यः भासते सः संसर्गमर्यादया भासते इत्युच्यते। तत्र अयं संसर्गः द्विविधो भवति वृत्तिभास्यः संसर्गः एकः आकांक्षाभास्यः संसर्गः अपरः। उदाहरणार्थं घटपदस्य समवायसम्बन्धेन घटत्वविशिष्टः घटः अर्थः। घटपदस्य समवायसम्बन्धेन घटत्वविशिष्टे घटे शक्तिः इत्युच्यते। शक्तिर्नाम वृत्तिविशेषः घटपदस्य वृत्तिः घटपदस्य शक्तिः। कुत्र शक्तिः? घटत्वे समवायसम्बन्धे घटे च। समवायसम्बन्धेन घटत्वविशिष्टः घटः घटपदशक्त्यर्थः। तत्र शक्तिः त्रितये अङ्गीक्रियते घटत्वे समवायसम्बन्धे तथा घटे च। अत्र यः समवायः घटघटत्वयोः भासते
अयम् वृत्तिभास्यः संसर्गः यतो हि तस्मिन् समवाये घटपदस्य वृत्तिः शक्तिरूपा वृत्तिः अस्ति तद्बलात् समवाय संसर्गः भासते अयम् वृत्तिभास्यः संसर्गः एवम् आकांक्षाभास्यः संसर्गः भवति तत्र नीलो घटः इति वाक्ये नीलपदार्थ घटपदार्थयोः यः अभेदः भासते स च अभेदः न वृत्तिभास्यः यतो हि तस्मिन् वाक्ये कस्यापि पदस्य घटपदस्य वा नीलपदस्य वा तादात्म्ये शक्तिर्नास्ति वृत्तिर्नास्ति किन्तु आकांक्षाबलाद् भासते आकांक्षा तत्र प्रयोजिका समभिव्याहारस्तत्र प्रयोजकः तादात्म्यभाने अतः अयम् संसर्गः आकांक्षाभास्यः संसर्गः इत्युच्यते तत्र एवम् द्विविधः संसर्गः भवति वृत्तिभास्यः आकांक्षाभास्यश्चेति तत्र आकांक्षाभास्यः संसर्गः कः इति तस्य परिचयार्थम् व्युत्पत्तिवादे प्रथमम् वाक्यम् प्रवृत्तम् शाब्दबोधे च एकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भासते इति वाक्यम् तत्र एतद्वाक्यस्य अर्थस्तु स्पष्टः शाब्दबोधे एकपदार्थे अपरपदार्थस्य यथा नीलोघटः इत्यत्र एकपदार्थे घटपदार्थे अपरपदार्थस्य नीलपदार्थस्य संसर्गः अभेदाख्यः तादात्म्याख्यः संसर्गः संसर्गमर्यादया भासते इत्येवम् सरलतया अस्य वाक्यर्थस्य अर्थः स्फुरति अस्य वाक्यस्य शाब्दबोधः एवम् वर्ण्यते शाब्दबोधे वाक्यं तु एवं वर्तते शाब्दबोधे एकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भासते इति वाक्यम् शाब्दबोधे इति पदे सप्तमी विभक्तिः श्रूयते सप्तम्यर्थः निरूपितत्वम् शाब्दबोधपदम् प्रकृतिः शाब्दबोधपदार्थस्य तत्र निरूपितत्वे सप्तम्यर्थे निरूपितत्वे स्वनिष्ठनिरूपकता निरूपितत्वसम्बन्धेन अन्वयः शाब्दबोधनिष्ठनिरूपकता निरूपिता निरूपितता षष्ट्यर्थः निरूपितत्वम् एवम् तस्मिन्नर्थे प्रकृत्यर्थस्य अनेन सम्बन्धेन अन्वयः षष्ट्यर्थस्य सप्तम्यर्थस्य निरूपितत्वस्य च स्वरूपसम्बन्धेन भासते इत्यत्र भासधात्वर्थे विषयतायाम् अन्वयः भासते इत्यत्र भासधात्वर्थः विषयत शाब्दबोधनिरूपिता विषयता इति लभ्यते एवम् संसर्गमर्यादया भासते इति वाक्यम् अस्ति तत्र संसर्गमर्यादया इति तृतीया विभक्तिः श्रूयते तृतीयार्थः अभेदः संसर्गमर्यादापदस्य संसर्गमर्यादाशब्दस्य आकाङ्क्षाप्रयोज्य सांसर्गिकविषयता इत्यर्थः संसर्गमर्यादाशब्दस्य आकाङ्क्षाप्रयोज्य सांसर्गिकविषयता इत्यर्थः पूर्वमेव इदमुक्तमस्ति यत् संसर्गता इति काचन विषयता शाब्दबोधे विषयता त्रैविध्यम् वर्तते विशेष्यता प्रकारता संसर्गता चेति तत्र यद्यपि संसर्गता द्विविधा दृश्यते एका वृत्तिप्रयोज्या संसर्गता अपरा आकाङ्क्षाप्रयोज्या संसर्गता इति प्रकृते च आकाङ्क्षाप्रयोज्या संसर्गता अथवा सांसर्गिकविषयता संसर्गमर्यादापदेन विवक्षिता वर्तते संसर्गमर्यादापदार्थस्य एतादृशविषयत्वस्य
तृतीयार्थे अभेदे अन्वयः आधेयता सम्बन्धेन अभेदे अन्वयः एवं भासते इत्यत्र आख्यातार्थः आश्रयत्वं भासदात्वर्थः विषयता इति पूर्वमेव उक्तम् विषयतायाः आश्रयत्वे आख्यातार्थे निरूपितत्वसम्बन्धेन अन्वयः आश्रयत्वस्य च आख्यातार्थस्य संसर्गपदार्थे प्रथमान्तार्थे अन्वयः नैयायिकैः प्रथमान्तार्थ मुख्यविशेषक शब्दबोधः स्वीक्रियते अस्मिन् वाक्ये प्रथमान्तं पदं भवति संसर्गः इति पदम् शब्दबोधे च एकपदार्थे अपरपदार्थस्य संसर्गः इत्यत्र यः संसर्गः इति प्रथमान्तं पदं वर्तते तदर्थे संसर्गे अत्र आख्यातार्थस्य आश्रयत्वस्य अन्वयो भवति एकपदार्थे अपरपदार्थस्य इति पदद्वयं श्रूयते एकपदार्थस्य इत्यत्र षष्ट्यर्थः प्रतियोगित्वम् एकपदार्थनिष्ठ प्रतियोगितायाः निरूपकत्वसम्बन्धेन संसर्गे अन्वयः अपरपदार्थस्य एकपदार्थे इत्यत्र सप्तम्यर्थः अनुयोगित्वम् अपरपदार्थस्य इत्यत्र षष्ट्यर्थः प्रतियोगित्वम् एवञ्च एकपदार्थानियोगिकः अपरपदार्थानियोगिकः यः संसर्गः सः संसर्गः शाब्दबोधे संसर्गमर्यादया भासते तदर्थः एवम् अपरपदार्थस्य एकपदार्थानियोगिकः अपरपदार्थप्रतियोगिकः यः संसर्गः सः संसर्गमर्यादया भासते संसर्गमर्यादा नाम आकांक्षा प्रयोज्य सांसर्गिकविषयता तदभिन्ना या विषयता नाम सांसर्गिकविषयतेव तादृशविषयतानिरूपित आश्रितावान् शब्दबोधनिरूपिता संसर्गमर्यादाभिन्ना विषयता या वर्तते तदा तादृशविषयताश्रयः एकपदार्थानियोगिकः अपरपदार्थस्य अपरपदार्थप्रतियोगिकः संसर्गः इत्येवम् अस्य वाक्यस्य शब्दबोधः मया पूर्वमेव इदम् उदाहृतं वर्तते नीलोघटः इत्यत्र एकपदार्थे घटपदार्थे अपरपदार्थस्य नीलपदार्थस्य यः संसर्गः तादात्म्यरूपः भासते सः संसर्गमर्यादया भासते आकाङ्क्षाप्रयोज्य सांसर्गिकविषयतावान् अर्थात् अत्र आकाङ्क्षाप्रयोज्य विषयता वर्तते सांसर्गिकविषयता वर्तते इत्येवं रीत्या तत्र भेदान्वयः अभेदान्वयश्च यः आकाङ्क्षाप्रयोज्यः वर्तते आकाङ्क्षाप्रयोज्यविषयताश्रयः वर्तते तादृशसंसर्गस्य परिचयः अनेन वाक्येन कृतो वर्तते तत्र एतद्वाक्यस्य अर्थैव किञ्चित् विचार्यते विशेषतः व्याख्याकारेण भच्छाजामहाशयेन तत्र विचारः क्रियते तत्र एकपदार्थे इत्यत्र एकपदस्य अर्थः एकत्वं कुत्र अन्वेति एकं यत्पदं तदर्थे अपरं यत्पदं तदर्थः तदर्थस्य संसर्गः संसर्गमर्यादया भासते इत्याशयो वा अथवा एकः यः पदार्थः तस्मिन् अपरः यः पदार्थः तस्य संसर्गः संसर्गमर्यादया भासते इत्यर्थो वा अथवा पदार्थशब्दस्य पदार्थतावच्छेदकावच्छिन्न इत्यर्थः तत्र एकत्वं पदार्थतावच्छेदके अन्वेति एकत्ववत् पदार्थतावच्छेदकावच्छिन्ने अपरत्ववत् पदार्थतावच्छेदकावच्छिन्नस्य संसर्गः संसर्गमर्यादया भासते इत्यर्थो वा इति तत्र विचारः क्रियते एकं यत्पदम् उदाहरणार्थम् एकं यत्पदं घटपदम् तदर्थे तत्र अपरं यत्पदं नीलपदं तदर्थस्य संसर्गः संसर्गमर्यादया भासते इति अर्थः स्पष्ट एव अयमर्थः स्वीक्रियते इति तु वक्तुं न शक्यते यतोहि
चैत्र पचति इति वाक्यम्। तत्र पशुधातोः विक्लित्यनुकूल व्यापारः अर्थः आख्यातार्थः आख्यातार्थः वर्तमानकालः कृतिश्च। वर्तमाने लट् तत्र लट् लकारस्य वर्तमानकालोऽप्यर्थः। नैयायिकैः लकारस्य तत्र कृतौ शक्तिः अङ्गीकृता, न तु कर्तरि वैयाकरणरीत्या कर्तरिशक्तिर्नाङ्गीक्रियते। एवञ्च वर्तमानकालः कृतिः इत्यर्थद्वयम् आख्यातस्य। आख्यातार्थस्य वर्तमानकालस्य आधेयतासम्बन्धेन कृतौ अन्वयः। वर्तमानकालनिष्ठा कृतिः, वर्तमानकालीना कृतिः। एवं पचति इत्यत्र पचदात्वर्थस्य विकृत्यनुकूलव्यापारस्य अनुकूलतासम्बन्धेन कृतौ अन्वयः। कृतेश्च आश्रयतासम्बन्धेन प्रथमान्तार्थे चैत्रे अन्वयः। एवञ्च विकृत्यनुकूलव्यापारानुकूला वर्तमानकालीना या कृतिः तदाश्रयश्चैत्रः इति शाब्दबोधः तस्माद्वाक्यादङ्गीक्रियते। तत्र आख्यातार्थस्य कालस्य कृतौ अन्वयः स्वीक्रियते। कालकृत्योः यः संसर्गः आधेयत्वपूर्वसंसर्गः भासते, स च संसर्गः न वृत्तिभास्यः किन्तु आकाङ्क्षाभास्यः। अर्थद्वयम् आख्यातस्य वर्तमानकालः एकः अर्थः, कृतिश्च अपरो अर्थः। वर्तमानकालस्य च आधेयतासम्बन्धेन कृतावन्वयः। अयञ्च आधेयत्वसंसर्गः आकाङ्क्षाभास्यः। इदानीम् आकाङ्क्षाभास्यानां सर्वेषामपि संसर्गाणाम् अस्मिन् वाक्ये सङ्ग्रहः क्रियते, परिचयः क्रियते। एकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भासते इत्यनेन वाक्येन आकाङ्क्षाभास्यानां सर्वेषां सङ्ग्रहः करणीयः। परन्तु कालकृत्योः यः संसर्गः भासते तस्य सङ्ग्रहः अनेन न कृतो भवति। कुत इति चेत्, तत्र एकं यत् पदम् आख्यातपदम् तदर्थे कृतौ, अपरं यत् पदम् तन्नास्ति। आख्यातभिन्नपदस्य अर्थः न भवति वर्तमानकालः, किन्तु एकस्यैव पदस्य अर्थद्वयम्, तयोश्च परस्परं संसर्गः भासते इत्यस्ति स्थितिः। अतः कालकृत्योः यः संसर्गः संसर्गमर्यादया भासते तस्य संसर्गस्य सङ्ग्रहो न स्यात् यदि एकत्वस्य पदे अन्वयः क्रियते। तर्हि मास्तु एकत्वस्य पदे अन्वयः, पदार्थे अन्वयः क्रियते। एवञ्च पदमेकं भवतु नाम पदार्थद्वयं वर्तते, अर्थौ भिन्नौ। एकः यः पदार्थः कृतिः तस्यां कृतौ, अपरः यः पदार्थः कालः वर्तमानकालः तस्य आधेयतासम्बन्धेन इति तस्य सङ्ग्रहः कर्तुं न शक्यते, कर्तुं शक्यते इति चेत्, यद्यपि इयम् अनुपपत्तिः परिहृता भवति, परन्तु नीलोघटः इत्यत्र घटपदार्थे नीलपदार्थस्य यः तादात्म्यं संसर्गः भासते तस्य तादात्म्यसंसर्गस्य आकाङ्क्षाभास्यस्य सङ्ग्रहो न स्यात्। यतोहि एकः यः पदार्थः घटपदार्थः तस्मिन् अपरः यः पदार्थः नीलरूपवान् इति वक्तव्यम्, परन्तु नीलरूपवतः घटस्य च अभेदैव वर्तते, तयोः भेदो नास्ति। अतः अयं पदार्थः एकः, तद्भिन्नः पदार्थः अपरः नीलपदार्थः इति वक्तुं न शक्यते। एवञ्च नीलघटयोः यः तादात्म्यसंसर्गः आकाङ्क्षाभास्यः तस्य सङ्ग्रहो न स्यात् इत्यस्ति अनुपपत्तिः। तर्हि मास्तु एकत्वम् अत एव पदार्थेऽपि नान्वेति, किन्तु पदार्थतावच्छेदके अन्वेति। एकं यत्पदार्थतावच्छेदकं तदवच्छिन्ने, अपरं यत्पदार्थतावच्छेदकं तदवच्छिन्नस्य संसर्गः
संसर्ग मर्यादया भासते इत्येवं व्याख्या क्रियते। एवं च प्रकृते नानुपपत्तिः एकं यत् पदार्थतावच्छेदकं घटत्वं घटनीलयोः अभेदो वर्तते घटत्वनीलत्वयोः अभेदो नास्ति। एवं च एकं यत् पदार्थतावच्छेदकं घटत्वं तदवच्छिन्ने अपरं यत् पदार्थतावच्छेदकं नीलत्वं तदवच्छिन्नस्य संसर्गः तादात्म्यं संसर्गमर्यादया भासते इति वक्तुं शक्यते अनुपपत्तिर्नास्ति इति चेत् अत्र अत्राप्यस्ति काचिद् अनुपपत्तिः। संपन्नो व्रीहिः इत्येकं वाक्यं संपन्नो व्रीहिरित्यत्र संपन्नपदार्थस्य व्रीहौ अभेदः भासते। इदानीं कृषिवलेन कृषिः कृता सस्य समृद्धि धान्य समृद्धिर्जाता तदानीं तस्य व्रीहि समृद्धिं दृष्ट्वा संपन्नो व्रीहिः इति प्रयोगः क्रियते। व्रीहि शब्दः एकवचनान्तो वर्तते व्रीहिः इति एकत्ववतः एकवचनस्य एकत्वं अर्थः एकत्वविशिष्टस्य व्रीहेः संपन्नाभेदः कथं संपन्नपदार्थाभेदः कथं बहूनां व्रीहीणां समुदायः संपन्नः इति वक्तुं शक्यते नहि एकः व्रीहिकणः संपन्नः इति वक्तुं न शक्यते खलु। तस्मात् तत्र संपन्नो व्रीहिरित्यत्र कथं शब्दबोधः इति विचार्य तत्र एकत्वं व्रीहौ नान्वेति किन्तु व्रीहिपदार्थतावच्छेदके व्रीहित्वे तस्य अन्वयः इत्येवं स्वीक्रियते। जात्येकवचनम् इत्युच्यते एकं यद्व्रीहित्वं तदवच्छिन्ने तदवच्छिन्ने संपन्नपदार्थाभेदः प्रतीयते इत्युक्तौ अनुपपत्तिर्नास्ति इत्युच्यते। एवञ्च एकत्वस्य पदार्थतावच्छेदके अन्वयः एकत्वं एकत्वव्रीहित्वयोः यः संसर्गः भासते स च संसर्गः आकाङ्क्षाभास्यः नहि तस्मिन् संसर्गे कस्यापि पदस्य शक्तिरस्ति अथवा लक्षणा क्रियते तस्य आकाङ्क्षाभास्यस्य सङ्ग्रहो न स्यात् इत्यापत्ति क्रियते। यतोहि तत्र किं वक्तव्यं व्रीहित्वे एकपदार्थे व्रीहित्वे अपरपदार्थः यः एकत्वम् एकवचनार्थः एकत्वम् एकस्मिन् पदार्थे एकपदार्थे व्रीहित्वे अपरपदार्थस्य एकत्वस्य एकवचनार्थस्य एकत्वस्य अन्वयः भासते संसर्गमर्यादया इति तस्य सङ्ग्रहः करणीयः। किन्तु एकपदार्थे इत्यस्य इदानीं व्याख्या कृता वर्तते एकं यत् पदार्थतावच्छेदकं तदवच्छिन्ने अपरं यत् पदार्थतावच्छेदकं तदवच्छिन्नस्य संसर्गः संसर्गमर्यादया भासते इत्येवं व्याख्या कृता वर्तते। एवञ्च एकं यत् पदार्थतावच्छेदकं व्रीहित्वनिष्ठं पदार्थतावच्छेदकं किमपि ग्राह्यम् तादृशपदार्थतावच्छेदकावच्छिन्ने व्रीहित्वे अपरं यत् पदार्थतावच्छेदकम् एकत्वनिष्ठं पदार्थतावच्छेदकं यत् एकत्वत्वं गृह्यताम् एकत्वत्वं पदार्थतावच्छेदकं तदवच्छिन्नस्य एकत्वस्य संसर्गः संसर्गमर्यादया भासते इति वक्तव्यम्। एकवचनस्य एकत्वत्वावच्छिन्ने शक्तिः एकवचनस्य अर्थः एकत्वं भवति एकत्वं नाम एकत्वत्वविशिष्टम् एवञ्च एकत्वत्वावच्छिन्नम् एकवचनार्थः तत्र पदार्थः एकत्वं पदार्थतावच्छेदकं भवति एकत्वत्वं तत्र अनुपपत्तिर्नास्ति। परन्तु व्रीहिपदार्थः कः व्रीहिपदस्य व्रीहित्वावच्छिन्ने शक्तिः व्रीहित्वं जातिः अस्याः जातेः स्वरूपतः भानम् तद् किञ्चिद् रूपेण भानमस्ति अतः तत्र व्रीहित्वरूपस्य पदार्थतावच्छेदकस्य किञ्चिद् रूपेण भानं नास्ति अथवा
न व्रीहित्वावच्छिन्ने व्रीहित्वे व्रीहिपदस्य शक्तिर्नास्ति। तत्र पदार्थतावच्छेदकं व्रीहित्वत्वं न भवति। अतः व्रीहित्वं व्रीहिपदाद्यद्भासते सः किञ्चिद्रूपेण न भासते। पदार्थतावच्छेदके भूतेन किञ्चिद्रूपेण व्रीहित्वस्य भानं नास्ति। अतः ये पदार्थतावच्छेदक अनवच्छिन्ने व्रीहित्वे एव एकत्वस्य अन्वयः क्रियते। न तु एकं यत् पदार्थतावच्छेदकं तदवच्छिन्ने व्रीहित्वे अपरं पदार्थतावच्छेदकं यद् एकत्वत्वं तदवच्छिन्नस्य अन्वयः भासते इति वक्तुं शक्यते। अतः अत्र व्रीहित्वैकत्वयोः आकांक्षाभास्यः संसर्गः अत्र न संगृहीतो भवति इत्येवं तत्र इयम् अनुपपत्तिर् एवं पक्षत्रयेऽपि अनुपपत्तयः भासन्ते। तत्र इदं शङ्क्यते तृतीयः पक्षः एव स्वीक्रियते। एकं यत् पदार्थतावच्छेदकं तदवच्छिन्ने अपरं यत् पदार्थतावच्छेदकं तदवच्छिन्नस्य अन्वयः आकांक्षाभास्यः इत्येव व्याख्या क्रियते। तर्हि सम्पन्नो व्रीहिरित्यत्र व्रीहिपदार्थतावच्छेदके व्रीहित्वे खलु एकवचनार्थस्य एकत्वावच्छिन्नस्य अन्वयः क्रियते। तस्य संसर्गः आकांक्षाभास्यः कथं सङ्गृह्यते प्रकृते इति प्रश्ने तु अयं पक्षः परित्यज्यते सिद्धान्ते। सम्पन्नो व्रीहिरित्यत्र कथं शाब्दबोधः इति विचारः उत्तरत्र करिष्यते। तत्र तावत् व्रीहित्वजातौ अन्वयः एकत्वस्य इति प्रथमम् उक्त्वा अयं पक्षः परित्यज्यते। कुतः परित्यज्यते इति चेत् अस्ति कश्चित् नियमः अन्वीतावच्छेदकेन रूपेण उपस्थिते एव पदार्थे पदार्थान्तरस्य अन्वयः भासते शाब्दबोधे। तत्र अन्वयितावच्छेदकेन रूपेण उपस्थिते पदार्थे कस्मिंश्चित् पदार्थे पदार्थान्तरस्य अन्वयः भासते इत्येवं नियमः कश्चन स्वीक्रियते। प्रकृते च व्रीहित्वे एकत्वस्य अन्वयः इत्येव वादः इति वादः सर्वथा न युक्त एव। यतोहि व्रीहिपदात् यदा व्रीहित्वं भासते तत् स्वरूपतः भासते। स्वरूपतः व्रीहित्वावच्छिन्ने व्रीहौ व्रीहिपदस्य शक्तिः। व्रीहित्वस्य स्वरूपतः भानम् न तु व्रीहित्वत्वेन रूपेण इति हेतोः व्रीहित्वं तावत् व्रीहिपदात् न किञ्चिद्रूपेण भासते। अतः तत्र अन्वयितावच्छेदकं किमपि नास्ति। यदि व्रीहित्वे अन्वयः क्रियते व्रीहित्वम् अन्वयी अन्वयिता व्रीहित्वनिष्ठा अन्वयितावच्छेदकं व्रीहित्वत्वम् इति तु वक्तुं न शक्यते। कुतः व्रीहित्वत्वावच्छिन्ने व्रीहित्वे व्रीहिपदस्य शक्तिर्नाङ्गीक्रियते। किन्तु स्वरूपतः व्रीहित्वावच्छिन्ने व्रीहौ व्रीहिपदस्य शक्तिरस्ति। अतः तत्र अन्वीतावच्छेदकेन रूपेण उपस्थिते एव पदार्थे पदार्थान्तरस्य अन्वयः इति नियमस्य सिद्धान्ततत्वात् तन्नियमभङ्गभिया अत्र व्रीहित्वे एकवचनार्थस्य अन्वयः इति नाङ्गीक्रियते। किन्तु व्रीहावेव अन्वयः इति सिद्धान्त्यते। व्रीहौ एकत्वं नास्ति खलु सम्पन्नाभिन्ने व्रीहौ सम्पन्नाभिन्नाः व्रीहयो भवन्ति। तत्र एकत्वं तत्र नास्ति खलु इति पूर्वमेव आक्षेपः कृतः। यद्यपि परन्तु यद्यपि एकत्वं साक्षात् सम्बन्धेन तत्र नास्ति समवायसम्बन्धेन एकत्वं व्रीहिषु नास्ति। किन्तु परम्परासम्बन्धेन स्वाश्रयाश्रयत्वसम्बन्धेन एकत्वस्य व्रीहावेव अन्वयः क्रियते। एकत्वं यद्वर्तते एकवचनार्थः एकत्वं तस्य आश्रयः व्रीहित्वं तदाश्रयः तदाश्रयाः भवन्ति व्रीहयः। एवञ्च अनेकेषु व्रीहिष्वपि एकत्वं स्वाश्रयाश्रयत्वसम्बन्धेन वर्तते इत्येवमेव तत्र
वाक्यार्थः निरूप्यते। इदानीम् अनुपपत्तिर्नास्ति यतः व्रीहित्वं तत्र अन्वीतावच्छेदकं भवति। एकत्वस्य व्रीहौ अन्वयः क्रियते चेत् अन्वीतावच्छेदकं व्रीहित्वं तेन रूपेण उपस्थितेषु व्रीहिषु एकत्वस्य एकवचनार्थस्य स्वाश्रयाश्रयित्वसम्बन्धेन अन्वयः इत्येवम् अङ्गीकार्य न काचित् अनुपपत्तिः। एवञ्च एकं यत्पदार्थतावच्छेदकं तदवच्छिन्ने अपरं यत्पदार्थतावच्छेदकं तदवच्छिन्नस्य संसर्गः संसर्गमर्यादया भासते इति तृतीयः पक्ष एव अस्माभिरङ्गीक्रियते। एकं यत्पदार्थतावच्छेदकं व्रीहित्वं तदवच्छिन्ने व्रीहौ अथवा व्रीहिषु अपरं यत्पदार्थतावच्छेदकम् एकत्वं तदवच्छिन्नस्य अन्वयः स्वाश्रयाश्रयित्वसम्बन्धेन अन्वयः क्रियते। स च स्वाश्रयाश्रयित्वसम्बन्धः संसर्गमर्यादया भासते इत्यङ्गीकारे न काचिदनुपपत्तिः। इत्येवं तृतीयः पक्षः एव अस्माभिः स्वीक्रियते इति चेत् अत्र अस्ति काचिदनुपपत्तिः। तत्र चैत्रस्य गुरुकुलम् इति वाक्यं श्रूयते। अत्र शब्दबोधः कथं वर्ण्यते इति चेत् चैत्रस्य इत्यत्र षष्ट्यर्थः निरूपितत्वम्। निरूपितत्वे प्रकृत्यर्थस्य चैत्रस्य निरूपितत्वसम्बन्धेन अन्वयः। चैत्रनिरूपितनिरूपितत्वम् चैत्रनिरूपितत्वमिति यावत् चैत्रनिरूपितत्वस्य षष्ट्यन्तार्थस्य गुरुत्वे अन्वयः। गुरुपदार्थैकदेशे गुरुत्वे अन्वयः। चैत्रनिरूपितं यद्गुरुत्वं तादृश गुरुत्वान् यः गुरुः तस्य कुलम् इत्येवम् अन्वयः स्वीक्रियते। तत्र तत्र तावत् षष्ट्यर्थनिरूपितत्वस्य गुरुत्वे पदार्थैकदेशे अन्वयः स्वीक्रियते। गुरुत्वं नाम न जातिः, यथा व्रीहित्वं घटत्वं पटत्वम् इत्यादिकं जातिरुच्यते। गुरुत्वं नाम उपदेशकत्वं, गुरुत्वं च उपदेशकत्वम्, अज्ञान परिहार निवर्तकत्वम् इत्यादिरूपेण गुरुत्वं निरूपयितुं शक्यम्। एवञ्च अन्वीतावच्छेदकरूपेण उपस्थिते अन्वीतावच्छेदिकेन रूपेण उपस्थिते गुरुत्वे तत्र षष्ट्यर्थस्य निरूपितत्वस्य अन्वयः। षष्ट्यर्थः निरूपितत्वावच्छिन्नम्, अतः तस्यापि किञ्चित् रूपेण एकत्वस्य उपस्थितिरस्ति। एकत्वनिरूपितत्वावच्छिन्नस्य षष्ट्यर्थस्य गुरुत्वावच्छिन्ने गुरुत्वे अन्वयः क्रियते। एवं रीत्या तत्र निरूपणं करणीयम्। तत्र तावत् अनुपपत्तिस्तु इयं भवति, एकं यत्पदार्थतावच्छेदकं तदवच्छिन्ने इत्यत्र एकं यत्पदार्थतावच्छेदकं गुरुत्वत्वं तदवच्छिन्ने गुरुत्वे, अपरं यत्पदार्थतावच्छेदकं निरूपितत्वं तदवच्छिन्नस्य निरूपितत्वस्य संसर्गः संसर्गमर्यादया भासते इत्येवं वक्तव्यम्। परन्तु गुरुत्वं परा गुरुपदार्थतावच्छेदकं गुरुत्वं भवति, न तु गुरुत्वत्वम्। गुरुपदार्थः गुरुः, पदार्थता गुरुनिष्ठा, पदार्थतावच्छेदकं गुरुत्वं तावदेव, न हि गुरुत्वत्वं पदार्थतावच्छेदकं भवति। पदार्थतावच्छेदकतावच्छेदकं भवेत्, पदार्थतावच्छेदकं तु गुरुत्वमात्रम्। अतः गुरुत्वत्वावच्छिन्नं पदार्थतावच्छेदकावच्छिन्नम् इति वक्तुं न शक्यते। अतः एकं यत्पदार्थतावच्छेदकावच्छिन्नं गुरुत्वम् इति वक्तुमेव न शक्यते इति हेतोः तत्र गुरुत्वे निरूपितत्वस्य यः संसर्गः सः संसर्गः अत्र सङ्ग्रहीतो न भवति इति शङ्का। तत्र इदमुच्येत, पदार्थतावच्छेदकत्वं तावत्
गुरुत्वे गुरुत्वत्वे उभयत्रापि वर्तते। गुरुत्वे साक्षात् पदार्थतावच्छेदकत्वमस्ति, गुरुत्वत्वे तु परंपरया अवच्छेदकत्वं वर्तते। एवञ्च प्रकृते पदार्थतावच्छेदकपदेन साक्षात् परंपरया वा पदार्थतावच्छेदकं विवक्षितम्। एवञ्च प्रकृते परंपरया यत् पदार्थतावच्छेदकं गुरुत्वत्वं तदवच्छिन्ने गुरुत्वे, अपरं यत् पदार्थतावच्छेदकं निरूपितत्वत्वं तदवच्छिन्नस्य निरूपितत्वस्य अन्वयः स्वरूपसंसर्गः आकांक्षाभास्यः भवति इति तस्य संग्रहः कर्तुं शक्यते इति चेत् एवं न वक्तव्यम्। पदार्थतावच्छेदकपदेन साक्षात् पदार्थतावच्छेदकं यत् तदेव ग्राह्यम्, परम्परया यत् पदार्थतावच्छेदकं तन्न ग्राह्यम् इत्येव निर्णयः करणीयः। कुत इति चेत् पशुपदं वर्तते, पशुपदस्य कोऽर्थः इति विचारे तत्र इदमुच्यते, लोमवल्लाङ्गूलवान् पशुः। लोमवत् यल्लाङ्गूलं तद्वान् पशुर्भवति। नहि सर्वे प्राणिनः लाङ्गूलवन्तः पशवः भवन्ति, किन्तु तेषु यल्लाङ्गूलस्य लोमवत्त्वं वर्तते, लोमवल्लाङ्गूलवान् सः पशुः इत्येवं पशुशब्दस्य शक्तिग्रहः एवमस्ति। तत्र लाङ्गूलं पशुशब्दार्थः लोमवल्लाङ्गूलवान्, पशुपदार्थता लोमवल्लाङ्गूलवन्निष्ठा, पदार्थतावच्छेदकं लोमवल्लाङ्गूलम्, लोमवल्लाङ्गूलं पदार्थतावच्छेदकम्। यदि पदार्थतावच्छेदकपदेन साक्षात् पदार्थतावच्छेदकं परम्परया पदार्थतावच्छेदकम् उभयमपि गृह्यते, तर्हि पशुपदार्थतावच्छेदकं साक्षात् लाङ्गूलं भवति, परम्परया पशुपदार्थतावच्छेदकं लोमानि भवन्ति। एवञ्च लोमलाङ्गूलयोः अत्र संसर्गः भासते, लोमवल्लाङ्गूलवान् पशुः, केनचन सम्बन्धेन संयोगसम्बन्धः भवतु, लाङ्गूले लोमानि संयुक्तानि वर्तन्ते, तादृश लोमवल्लाङ्गूलवान् पशुः। एवञ्च लोमलाङ्गूलयोः यः संयोगसम्बन्धः संयोगसंसर्गः भासते स च संयोगः वृत्तिभाष्यः संसर्गः। कुतः पशुपदस्य तत्रापि शक्तिरस्ति, लोमसु लाङ्गूले तयोः संसर्गे लाङ्गूलवति पशौ, एवम् एतेषु पदार्थेषु पशुपदस्य शक्तिरस्ति। एवञ्च लोमलाङ्गूलयोः यः संसर्गः भासते स च संसर्गः वृत्तिभाष्यः नास्ति, किन्तु आकांक्षा वृत्तिभाष्यः अस्ति न तु आकांक्षाभाष्यः। अनेन प्रथमवाक्येन शाब्दबोधे एकपदार्थस्य अपरपदार्थ एकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भासते इत्यनेन वाक्येन वृत्तिभाष्यः संसर्गः असङ्ग्राह्यः, आकांक्षाभाष्यः संसर्ग एव सङ्ग्राह्यो वर्तते। परन्तु इदानीं लोमलाङ्गूलयोः यः वृत्तिभाष्यः संसर्गः तस्यापि सङ्ग्रहः स्यात् इत्यापाद्यते, यतोहि साक्षात् पदार्थतावच्छेदकं भवति लाङ्गूलम्, एकं यत् पदार्थतावच्छेदकं नाम लाङ्गूलत्वं गृह्यताम्, तदवच्छिन्ने लाङ्गूले, अपरं यत् पदार्थतावच्छेदकं लोमत्वं तदवच्छिन्नस्य संसर्गः भवति खलु अयं संसर्गः, लोमलाङ्गूलयोः संसर्गः, एकं यत् पदार्थतावच्छेदकं तदवच्छिन्ने, अपरं यत् पदार्थतावच्छेदकं तदवच्छिन्नस्य संसर्गो भवति। अतः लोमलाङ्गूलयोः यः वृत्तिभाष्यः संसर्गः सोऽपि अत्र सङ्गृहीतः स्यात्, परन्तु सः व्यावर्तनीयः प्रकृते। एवञ्च पक्षत्रयेपि दोषास्सन्ति, कथमस्य वाक्यस्य विवरणं क्रियते इति आक्षेपः।
पदार्थांतरत्व व्यवहार द्वेधा द्विविधा दृश्यते पदभेद प्रयुक्त वृत्ति भेद प्रयुक्त घटपदार्थ नील पदार्थ भिन्नौ कुतत्र पदभेद प्रयोजक एवं आख्यातस्य वर्तमान कालः अर्थः कृतिः अन्यः अर्थः इति तत्र पदार्थांतरत्व व्यवहारः वृत्तिभेद प्रयुक्तश्च एवञ्च तदुभयसाधारण्येन अत्र अपरपदार्थत्वं विवक्ष्यते एतावता किमुच्यते इति चेत् एकपदार्थे अपरपदार्थस्य संसर्गः इत्यस्य संसर्गता विशिष्ट संसर्गत्वम् अपरपदार्थस्य संसर्गो नाम संसर्गता विशिष्ट संसर्गतावान् इत्यर्थः संसर्गतायां संसर्गता वैशिष्ट्यञ्च स्वतादात्म्य स्वनिरूपित प्रकारता विशिष्ट विशेषताकत्व स्वतादात्म्य स्वनिरूपित प्रकारता विशिष्ट विशेषताकत्व उभय संबंधेन तत्र स्वनिरूपित प्रकारता वैशिष्ट्यम् विशेषतायाञ्च स्वप्रयोजक पदभिन्न प्रयोज्यत्व स्वप्रयोजक वृत्तिज्ञानीय विषयता निरूपित विषयत्व अप्रयोज्यत्व एतद् अन्यतर संबंधेन एवम् उच्यते एवम् संसर्गता विशिष्ट संसर्गतावान् संसर्ग पदार्थः इति अनुगमं प्रदर्श्य एतद् वाक्यार्थः विवर्यते चेत् नास्ति कश्चित् दोषः तत्र वृत्तिभाष्यः संसर्गः अत्र न संग्रहीतो भवति आकांक्षाभाष्यः एव संसर्गः संग्रहीतो भवति नीलो घटः इत्यत्र घटपदार्थ नीलपदार्थयोः यः तादात्म्यसंसर्गः भासते तत्र तादात्म्यसंसर्गतायां संसर्गता विशिष्टत्वं वर्तते स्वं नाम संसर्गता तादात्म्यसम्बन्धेन संसर्गता विशिष्टं तस्यां संसर्गतायां वर्तते इति स्पष्टमेव स्वनिरूपित प्रकारता विशिष्ट विशेषताकत्व सम्बन्धेनापि वर्तते स्वं नाम संसर्गता नीलनिष्ठा स्वं नाम तादात्म्यनिष्ठा संसर्गता स्वनिरूपित प्रकारता नाम नीलनिष्ठा प्रकारता तद्विशिष्टा विशेषता घटनिष्ठा विशेषता तादृश विशेषता कत्वं तादृश विशेषता निरूपकत्वं तादात्म्यनिष्ठ संसर्गतायां वर्तते तत्र प्रकारता वैशिष्ट्यञ्च विशेषतायां स्वप्रयोजक पदभिन्न प्रयोज्यत्व स्वप्रयोजक वृत्तिज्ञानीय विषयता निरूपित विषयत्व अप्रयोज्यत्व एतद् अन्यतर सम्बन्धेन इत्युक्तं प्रकृते स्वन्नाम नीलनिष्ठा प्रकारता स्वप्रयोजकं पदं नीलपदं तद्भिन्नं पदं घटपदं तत्प्रयोज्यत्वं विशेषतायां वर्तते इति हेतोः तत्र स्वप्रयोजक पदभिन्न पद प्रयोज्यत्व सम्बन्धेन प्रकारता विशिष्टा विशेषता भवति तादृश प्रकारता विशिष्ट विशेषताकत्व सम्बन्धेन संसर्गता विशिष्ट संसर्गता भवति तादात्म्य संसर्गता तादृश संसर्गतावान् तादात्म्य संसर्गः अत्र संग्रहीतो भवति एवं आख्यातार्थ कालकृत्योः यः संसर्गः भासते तत्र यद्यपि पदभेदः नास्ति अथापि तत्र कालः प्रकारः कृतिश्च विशेष्य कार्यनिष्ठ प्रकारता विशिष्टं विशेषतायां स्वप्रयोजक वृत्तिज्ञानीय विषयता निरूपित विषयत्व अप्रयोज्यत्व सम्बन्धेन वर्तते इति हेतोः तस्यापि संसर्गस्य संग्रह कर्तुं शक्यते इत्येव सिद्धान्तः क्रियते आचार्य बहु जटिलं विषयं स्वीकृत्य व्युत्पत्तिवादस्तावत् अपेक्षितस्तु वर्तते अपि तु ग्रन्थज्ञानं बहुभिः न आप्तुं शक्यते मास्तु नाम यद्यपि साधु प्रयोगो भवति चेत् तर्हि तस्य फलं प्राप्तम् अपि तु ग्रन्थज्ञानं न इति चेदपि चिन्ता नास्ति इति अनेके मन्वते प्रायः जनाः बिभ्यति च तर्कशास्त्रे अवच्छेदकराशीन् दृष्ट्वा प्रायः जनाः पलायन्ते अपि तु भवद्भिः सम्यक् एतत् प्रतिपादितम् अस्माकमति एवमपि विद्यते ईदृशानां जटिलानां विषयाणां विषये किमपि आधुनिकप्रकारेण दृश्यश्रव्यादिमाध्यमेन
काचित् रुचिः यदि उत्पन्ना वर्तते प्रायः अग्रे जनानां भीतिः यदि अपैति तर्हि सम्यक् ज्ञानम् अवश्यं भविष्यति. भवद्भिः इदानीं पक्षत्रयस्तावत् उत्थापितः, तेषां मध्ये प्रत्येकं भेदोऽपि सम्यक् विवृतः. पुनः पुनः किञ्चित् तत्र मननेन, अन्यच्च विभिन्नप्रकारेण लेखनेन वा विभिन्नदृष्टान्तेषु येषाम् अन्वयेन वा याने वैशद्यम् अवश्यं प्राप्तुं शक्यते इति तावत् विश्वासः भवतां व्याख्यानात् अस्माकं सञ्जातोऽस्ति. केवलं तत्र जातिविषये किञ्चित् अस्माभिः ज्ञातव्यं विद्यते. जात्याकृतिव्यक्तेस्तु पदार्थः इति तु सूत्रे विद्यते. सिद्धान्तिभिः मतान्तरस्यैः एकं द्वौ वा तत्र न अङ्गीक्रियते विनापि तत् यद्वा अन्यत्र कुत्रचित् अन्तर्भावेणापि अस्य फलितोर्थः प्रकारान्तरेणापि यदि आसादयितुं शक्यः तर्हि सप्तयपदार्थः इति नैयायिकैः यत् प्रतिश्रुतं प्रायः तद्विनापि स एव अर्थः साधयितुं शक्यः स्यात्. अपितु तत्र सम्पूर्णव्रीहिः इति विषये यदा भवद्भिः एकत्वस्य कुत्र अन्वयः इत्यर्थे तृतीयः परिष्कारः कृतः. समाधानग्रन्थेऽपि परिष्कारस्य अपेक्षा वा दलप्रयोजनं वा यदा सम्यक् मनसि निधेयं भवति तत्समये अस्य सम्यक् स्पष्टता अपेक्षते. तदा किञ्चित् जातिवादविषये केवलम् अस्य यावता तत्र प्रासङ्गिकता अस्ति तावत् विवृण्वन्तु. तत्र यद्यपि तर्कशास्त्रं जटिलमेव भाति परन्तु कश्चन परिश्रमः आरम्भे करणीयः. तत्र पारिभाषिकानि पदानि यदि तत् सम्यक् परिचितानि भवन्ति तदानीं विचारः सुलभतया भवति. तादृशानि च पदानि कानिचिदेव भवन्ति न तु बहूनि वर्तन्ते. अतः सर्वस्मिन्नपि शास्त्रे तत्र पदपदार्थपरिचयः केषाञ्चन पदानां पदार्थानां च परिचयः आवश्यकः. तावता तर्कशास्त्रमपि सरलतया ज्ञातुं शक्यते. केवलं भयम् उत्पद्यते, भयस्य वस्तुतः किमपि कारणं नास्ति. अत्र जात्याख्यः कश्चन पदार्थः अङ्गीक्रियते नैयायिकैः. जातिर्नाम नित्यम् एकम् अनेकानुगतं सामान्यं. जातिः सामान्यम् इति पर्यायपदं तद्भवति. यश्च धर्मः नित्यः समवायसम्बन्धेन वर्तते अनेकेषु अनेकेषु पदार्थेषु समवायसम्बन्धेन वर्तते सः धर्मः नित्यः जातिः इति कथ्यते. उदाहरणार्थं गौः इति पदं गोत्वविशिष्टं गां वक्ति. गोत्वविशिष्टः गौः गोपदेन भासते. तत्र गोत्वरूपधर्मः जातिः इति कथ्यते. यतोहि गौः गौः इति यां कामपि गां दृष्ट्वा गौः इति व्यवहारः भवति. अनुगतव्यवहारः अनुगतं धर्मं कञ्चन अपेक्षते. अनुगतव्यवहारनिर्वाहार्थम् अनुगतः कश्चन सर्वेषु यत्र यत्र तत्पदस्य व्यवहारो भवति एकविधः व्यवहारो भवति तत्प्रयोजकतया एकः कश्चन धर्मः तेषु पदार्थेषु भवेदेव.